శ్రీ గణేశ పటిస్తున్నవారు పఠిస్తున్నవారు బాలసుబ్రహ్మణ్యం కలవలపల్లి అచం నిర్వికల్పం నిరాకారమేకం నిరానందం అద్వైతం ఆనందపూర్ణం परं निर्गुणं निर्विशेषं निरीहं परब्रह्मरूपं गणेशं भजेम परब्रह्मरूपं गणेशं भजेम गुणातीतमाद्यं चिदानन्दरूपं चिदाभासकं सर्वगं ज्ञानगम्यं मुनिध्येयम् आकाशरूपं परेशं परब्रह्मरूपं गणेशं भजेम जगत्कारणं कारणज्ञानरूपं सुरादिं सुखादिं युगादिं गणेशं जगद्व्यापिनं विश्ववन्द्यं सुरेशं परब्रह्मरूपं गणेशं भजेमा। रजो योगतो ब्रह्मरूपं श्रुतिज्ञम् सदा कार्यसक्तं हृदाचिन्त्यरूपम् <coughs> <coughs> जगत्कारणं सर्वविद्यानिधानं परब्रह्मरूपं गणेशं नता सदा सत्त्वयोगं मुदा क्रीडमानं सुरारिं हरन्तं जगत्पालयन्तम् अनेकावतारं निजज्ञानहारं सदा विष्णुरूपं गणेशं नमामः मो योगिनं रुद्ररूपं त्रिनेत्रं जयद्धारकं तारकं ज्ञानहेतुम् अनेकागमैः स्वं जनं बोधयन्तम् सदा सर्वरूपं गणेशं नमामः महा, महारं जनाज्ञानहारं त्रयीवेदसारं परब्रह्मपारम् मुनिज्ञानकारं विदूरे विकारं सदा ब्रह्मरूपं गणेशं नमामः निचैः वोषधी तर्पयन्तं करोद्यैः सरोघान् कलाभिः दिनेशं सुसन्तापहारं द्विजेशं शशाङ्कस्वरूपं गणेशं नमामः प्रकाशस्वरूपं नभोवायुरूपं विकाराधिहेतुं कलाकालभूतम् अनेकक्रियानेकशक्तिस्वरूपं सदा शक्तिरूपं गणेशं नमामः धानस्वरूपं महत्तत्त्वरूपं धरावारिरूपं दिगीशादिरूपम् असत्सत्स्वरूपं जगद्धेतुभूतं सदा विस्वरूपं गणेशं नता स्मः तदीये मनः स्थापयेत् अङ्घ्रियुग्मे जनो विघ्नसङ्ख्या न पीडां लभे सूर्यबिम्बे विशाले स्थितोऽयम् जनो ध्वान्तपीडाम् कथम् वा लभेत वयं भ्रामिताः सर्वथा अज्ञानयोगात् अलब्धा तवाङ्खिम् बहून् वर्षपूगान् इदानीम् अवाप्तास्तवैव प्रसादात् प्रपन्नान् सदा पाहि विश्वम्भरा इदं यः पठेत् प्रातरुत्थाय धीमान् त्रिसन्ध्यं सदा भक्तियुक्तो विशुद्धः स पुत्रान् श्रियं सर्वकामान् लभेत परब्रह्मरूपो भवेदन्तकाले इति गणेशपुराणे उपासनाखण्डे त्रयोदश अध्याये श्रीगणपतिस्तवः